अष्टाङ्गहृदयं सूत्रस्थानं चतुर्थोऽध्यायः रोगानुत्पादनीयः। अथातो रोगानुत्पादनीयाध्यायं व्याख्यास्यामः इति स्माहुरात्रेयादयो महर्षयः। वेगान्न धारयेद्वातविन्मूत्रक्षवतृक्षुधां निद्राकाशश्रमश्वासजृम्भाश्रुच्छर्दिरेतसाम् अधोवातस्य रोधेन गुल्मोदावर्तरुक्लमाः वातमूत्रशकृत्सङ्गदृष्ट्यग्निवधहृद्गदाः शकृतः पिण्डिकोद्वेष्टप्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विट्प्रवृत्तिश्च पूर्वोक्ताश्चामयाः स्मृताः अङ्गभङ्गाश्मरीबस्ति मेढ्रवंक्षणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगाः तदौषधं वर्त्यभ्यङ्गावगाहाश्च स्वेदनं बस्तिकर्म च अन्नपानै च विड्भेदि विड्रोधोत्थेषु यक्ष्मसु मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकैश्चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः उद्गारस्यारुचिः कम्पो विबन्धो हृदयोरसोः आध्मानकासहिध्माश्च हिध्मावत्तत्र भेषजम् शिरोर्तीन्द्रियदौर्बल्यमन्यास्तम्भार्दितं क्षुतेः तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयत्क्षितिं सक्तां स्नेहस्वेदौ च शीलयेत् शोषाङ्गसादबाधिर्यसम्मोहभ्रमहृद्गदाः तृष्णाया निग्रहात्तत्र शीतः सर्वो विधिर्हितः अङ्गभङ्गारुचिग्लानिकार्ष्यशूलभ्रमाः क्षुधः तत्र योज्यल्लघुस्निग्धमुष्णमल्पं च भोजनम् निद्राया मोहमूर्धाक्षिगौरवालस्य जृम्भिकाः अङ्गमर्दश्च तत्रेष्टः स्वप्नः संवाहनानि च कासस्य रोधात् तद्वृद्धिः श्वासारुचिहृदामयाः शोषे हिध्मा च कार्योऽत्र कासः सुतरां विधिः गुल्महृद्रोगसम्मोहाः श्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधिः पीनसाक्षिशिरोहृद्रुं मन्यास्तम्भारुचिभ्रमाः सगुल्मा बाष्पतस्तत्र स्वप्नो मद्यं प्रियाः कथाः विसर्पकोठकुष्ठाक्षिकण्डूपाण्ड्वामयज्वराः सकासश्वासरुल्लासव्यङ्गश्वयथवो वमेः गण्डूषधूमानाहारा रूक्षं भुक्त्वा तदुद्वमः व्यायामः श्रुतिरस्रस्य शस्नै चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थै च शस्यते शुक्रात्तत्स्रवणं गुह्य वेदनाश्वयथुज्वराः हृद्व्यथा मूत्रसङ्गाङ्गभङ्गवृद्ध्यश्मषण्ढताः ताम्रचूडसुराशालिबस्त्यभ्यङ्गावगाहनं बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रियाः स्त्रियः त्रुट्शूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते वेगोदीर्णधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः पवनो यत् प्रकुप्यति अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्ष्याद्वेषमात्सर्यरागादीनां जितेन्द्रियः यतेत च यथाकालं मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि रुद्धाः स्युर्जीवितच्छिदः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः
यथाक्रमै यथायोगमत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृष्ययोगांश्च कालवित् भेषजक्षपिते पथ्यमाहारैर्बृहणं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिभिः हृद्यदीपनभैषज्यसंयोगाद्रुचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नाननिरूहस्नेहबस्तिभिः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतान् दैर्घ्यमायुषः ये भूतविषवायवग्निक्षतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः त्यागः प्रज्ञापराधानामिन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्यानुवर्तनम् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनं भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अनुत्पत्त्यै समासेन विधिरेषः प्रदर्शितः निजागन्तुविकाराणामुत्पन्नानाय च शान्तये शीतोद्भवं दोषचयं वसन्ते विशोधनं ग्रीष्मजमभ्रकाले घनात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने रोगानुत्पादनीयो नाम चतुर्थोऽध्यायः।